श्री गुरुभ्यो नमः। परिभाषेन्दुशेखर ग्रंथे इदानीं प्रत्ययग्रहणे यस्मात् सह विहितः तदादेः तदन्तस्य ग्रहणम् इति परिभाषां वयं पठामः। परिभाषायाः किञ्चिदिव आरम्भः इतः पूर्वं कृतः। पूर्वतनपरिभाषा उणादयः अव्युत्पन्नानि प्रातिपदिकानि इति तद्विषये उक्तम्। अव्युत्पत्तिपक्षः पाणिनेः इष्टः इति। कुत्रचित् व्युत्पत्तिपक्षं यद्यपि सः स्वीकरोति तथापि सर्वत्र व्युत्पत्तिपक्षः इति न। प्रधानतया अव्युत्पत्तिपक्षः इष्टः। उणादि प्रत्ययानाम् अपि स्वीकारमुखेन कुत्रचित् अव्युत्पत्तिपक्षं स्वीकरोति आचार्यः इति तथा उक्तं तत्र। तत्र अधुनातनपरिभाषा प्रत्ययग्रहणे यस्मात् सः विहितः इति। अस्याः अपि अर्थः उक्तः। सूत्रेषु यदा प्रत्ययः निर्दिश्यते तदानीं सामान्यतया अस्माकं समीपे एकं वाक्यं प्रसिद्धं विद्यते, प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति। तर्हि यदि प्रत्ययः निर्दिश्यते तर्हि प्रत्ययान्तः ग्राह्यः। कुत्रचित् स्वतः एव आचार्यः अन्तशब्देन सह प्रत्ययं निर्दिशति। सनाद्यन्ता धातवः इत्यत्र स्वतः आचार्यः अन्तशब्दं निर्दिष्टवान् आचार्यपाणिनिः। तत्रैव ह्यः किञ्चिदिव उपोद्घातः प्रदर्शितः। सनाद्यन्ताः इत्युक्ते एकं प्रत्ययं स्वीकुर्मः सन् इति, तर्हि सन्नन्तः धातुः इति तत्र वाक्यं सम्पद्यते। सन्नन्तः इत्युक्ते कस्यापि समुदायस्य अन्ते सन् प्रत्ययः भवेत्। आदौ अन्ये बहवः शब्दाः भवितुम् अर्हन्ति, तदापि पूर्वत्र विद्यमानान् सर्वानपि शब्दान् मिलित्वा सन्नन्तः भवेत् किल इति तत्र आक्षेपः कृतः। तेन किं भवति, वाक्यावधिक अन्वाख्याने देवदत्त सु कृ स इति अस्ति। इदानीं सन्नन्तः अस्माकं सन्नन्तत्वेन कः अभिमतः इति पृष्टे कृ स इति अयमेव सन्नन्तत्वेन ग्राह्यः। सिद्धान्तत्वेन तदेव अभिमतं, परन्तु सूत्रे तथा नास्ति। सन्नन्तो धातुः सनाद्यन्ता धातवः इत्येव अस्ति। तर्हि सन् अन्ते यस्य सः इत्युक्ते देवदत्त सुकृस इति सम्पूर्णं सन्नन्तं स्यात्। सम्पूर्णस्य धातुः इति संज्ञा। तर्हि संज्ञकोः इति द्वित्वम् एकाचो द्वे प्रथमस्य इति द्वित्वं तावत् कस्य भवति इत्युक्ते देव इत्यत्र तस्य कदाचित् स्यात्, तत् न इष्टम्। अतः येनां परिभाषाम् अवतारयति। प्रत्ययग्रहणे कुत्र प्रत्ययग्रहणमस्ति, प्रत्ययनिर्देशः सनाद्यन्ता धातवः इति सन् इति प्रत्ययः निर्दिष्टः। प्रत्ययग्रहणे यस्मात् सः विहितः, कस्मात् सन् प्रत्ययः विहितः, कृ इत्यस्मादेव विहितः। यद्यपि वाक्यावधिक अन्वाख्याने पूर्वत्र बहवः सन्ति, बहवः भवितुम् अर्हन्ति, प्रकृते देवदत्तासु इति एतत् सर्वमस्ति, तथापि कस्मात् सः सन् प्रत्ययः विहितः इति पृष्टे कृ इत्यस्मादेव विहितः। किं कारणं, धातोः एव किल सन् प्रत्ययः विधीयते। अत्र धातुसंज्ञा कस्य, कृ इत्यस्य एव, न तु देवदत्तासु इत्यादीनाम्। एवञ्च यस्मात् प्रत्ययः विहितः, कस्मात् विहितः, कृ इत्यस्मात् विहितः। तदादेः इत्युक्ते तच्छब्देन प्रकृतिः, सन् प्रत्ययस्य प्रकृतिः ग्राह्या। तदादेः इत्युक्ते प्रकृत्यादेः। प्रकृत्यादेः नाम सा आदिः यस्य सः तदादिः शब्दः इत्युक्ते एकस्मिन् शब्दसमुदाये सा आदिः स्यात्, सः प्रकृतिशब्दः आदिः स्यात्, तथा स्यात् तदादेः। एवञ्च सः आदिः यस्य सः तदादिः तस्य तदादेः। तदन्तस्य इत्यत्र तच्छब्देन कः ग्राह्यः, प्रत्ययः। तर्हि सः अन्ते यस्य सः तदन्तः। एवञ्च सूत्रे सन् इति निर्दिश्यते,
सन् इत्यस्य अर्थः अस्माभिः कथं ग्राह्यः इति पृष्टे सन् प्रकृत्यादिकः सन्नन्तः इति ग्राह्यम्। एवञ्च धातुः इति कस्य संज्ञा? न केवलं सन्प्रत्ययस्य, न केवलं सन्नन्तस्य यस्य कस्यापि, अपितु सन् प्रकृत्यादिकस्य सन्नन्तस्य धातुः इति संज्ञा। सः शब्दः कथं स्यात्? स्वयं सन् प्रकृत्यादिकः स्यात्, स्वयं सन्नन्तः अपि स्यात्। एतादृशशब्दः प्रकृते कः? कृस। कृस इति समुदायः, शब्दसमुदायः कथमस्ति इत्युक्ते सन् प्रकृत्यादिकः। सनः प्रकृतिः कृ, सः आदिः अस्ति कस्य? कृस इति समुदायस्य। सन् प्रकृत्यादिकः। पुनश्च सः कथं विद्यते? सन्नन्तः अपि विद्यते। कुत्र? सन् अन्तः, अन्ते अस्ति, अतः सन्नन्तः। एवं रीत्या यत्र यत्र व्याकरणशास्त्रे प्रत्ययः निर्दिश्यते तत्र सर्वत्र एवं रीत्या एव अर्थः स्वीकर्तव्यः। प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणम्। एवञ्च तदादिः तदन्तः इति एतदुभयं शब्दसमुदायस्य विशेषणं। सः शब्दसमुदायः तदादिः स्यात्, स एव शब्दसमुदायः तदन्तः स्यात्। तत् शब्दस्वरूपं तदादि स्यात्, तत् शब्दस्वरूपं तदन्तं स्यात्। नपुंसकलिङ्गं यदा शब्दस्वरूपम् इति गृह्यते तदानीम् एवं भवतु। इदानीम् इयं परिभाषा व्याकरणशास्त्रे केन प्रकारेण सिद्धा? ज्ञापकम् अस्ति वा? एवं प्राचीनपरिभाषा व्याकरणशास्त्रे, पाणिनिव्याकरणशास्त्रे अङ्गीकर्तुं शक्या इत्यत्र गमकं किं, ज्ञापकं किम्, अथवा न्यायः विद्यते वा, अथवा वचनं विद्यते वा? वचनम् इत्युक्ते स्वतः एव वार्तिककारः पठितवान् स्यात् अथवा भाष्यकारः पठितवान्, तथा किमपि अस्ति वा इति पृच्छति। तदानीं वदति नागेशभट्टः, ननु अत्र एकं सूत्रं विद्यते, तस्य सूत्रस्य यदि पर्यालोचनं कुर्मः तर्हि तस्य सूत्रस्य पर्यालोचनया यः अर्थः प्राप्यते स एव अर्थः अनया परिभाषया प्राप्यते, अथवा अनया परिभाषया यः अर्थः प्राप्यते स एव अर्थः एकस्य सूत्रस्य पर्यालोचनेन भवति इति। एवञ्च सूत्रतः एव अयम् अर्थः सिद्धः। तर्हि सूत्रतः तादृश अर्थस्य प्राप्तिः विलम्बेन भवति, परिभाषया अर्थप्राप्तिः तावत् स्पष्टं सुलभं भवेत् इति भेदः तावदेव। भवतु, कस्य सूत्रस्य पर्यालोचना, कथं वा पर्यालोचनम् इति पृष्टे वदति, यस्मात् प्रत्ययविधिः तदादिप्रत्ययेऽङ्गम् इति एकं सूत्रं। तत्सूत्रं किं करोति इत्युक्ते अङ्गम् इति एकां संज्ञां तावत् प्रतिपादयति, अङ्गसंज्ञां विधत्ते तत्सूत्रं। यस्मात् प्रत्ययविधिः तदादिप्रत्यये अङ्गम्। अङ्गम् इति कस्यचित् संज्ञा। कस्य संज्ञा? यस्मात् शब्दस्वरूपात् एकः प्रत्ययः विधीयते तं प्रत्ययं प्रति पूर्वत्र विद्यमानः अङ्गम् इति भवति। पूर्वत्र विद्यमानः कथं स्यात् इत्युक्ते सः प्रत्ययः यस्मात् प्रकृतिभागात् विहितः, सः प्रकृतिभागः आदिः स्यात् कस्यचित् शब्दसमुदायस्य, तदेव तदादि इत्युक्तं। यस्मात् प्रत्ययविधिः, यस्मात् प्रकृतिभागात् प्रत्ययः विधीयते तदादि, तत्प्रकृतिभागादि शब्दस्वरूपं, तत्प्रकृतिभागादिकं शब्दस्वरूपम् इत्युक्ते यस्य शब्दस्वरूपस्य आदौ प्रत्ययस्य आदिभूतः प्रकृतिभागः, प्रत्ययस्य पूर्वावधिभूतः प्रकृतिभागः आदिः विद्यते तदादि, तस्य किं भवति? अङ्गम् इति संज्ञा। कदा? तस्मिन् प्रत्यये परे इत्युक्ते तं प्रत्ययं निमित्तीकृत्य इदम् अङ्गं भवति। किमर्थम् एवं यस्मात् प्रत्ययविधिः तत् प्रत्ययेऽङ्गम् इति वक्तुं शक्नुमः, परन्तु तथा न उक्तं। किं कारणम् इत्युक्ते पश्यन्तु, एकः प्रकृतिभागः प्रत्ययः विधीयते, इदानीं यस्मात् प्रत्ययविधिः तत् अङ्गम् इत्युक्ते अस्य प्रकृतिभागस्य एव अङ्गम् इति संज्ञा स्यात्, परन्तु
तदादि इति एवम् अर्थवर्णे किं भवति इदं फलं वदामि अहं प्रकृतिः विद्यते प्रकृतिम् आधारीकृत्य प्रत्ययः विधीयते इदानीम् अस्मिन् प्रत्यये परे अस्य प्रकृतिभागस्य अस्य प्रत्ययभागस्य च मध्ये एकः शब्दः आगतः एकः विकरणप्रत्ययः आगतः इति चिन्तयन्तु तदानीं किं भवति प्रकृतिः विकरणप्रत्ययः इति मिलित्वा अङ्गम् इति संज्ञा भवति किं कारणं यस्मात् इत्युक्ते अस्मात् प्रकृतिभागात् प्रत्ययविधिः कोऽपि प्रत्ययः विधीयते तत् अङ्गम् इत्युक्ते प्रकृतिः एव अङ्गं स्यात् तदादि इत्युक्ते तादृशप्रकृतिभागः आदिः स्यात् यस्य समुदायस्य इत्युक्ते विकरणप्रत्यय आगमन अनन्तरं प्रकृतिः विकरणं मिलित्वा एकः शब्दसमुदायः तस्य शब्दसमुदायस्य आदौ कः विद्यते सः प्रकृतिभागः विद्यते एवञ्च सः शब्दसमुदायः तदादिः तदादेः अङ्गसंज्ञा इत्युक्ते मध्ये यद्यपि बहवः शब्दाः आगच्छेयुः मध्ये मिलित्वा अङ्गमिति संज्ञा भवति उदाहरणम् इदानीं भवति इति विद्यते भूधातुः विद्यते भूधातुं निमित्तीकृत्य तिपि प्रत्ययः भवति अस्मिन् सन्दर्भे तिप् इति प्रत्ययं प्रति अङ्गं किम् इत्युक्ते केवलं भू इत्येव यस्मात् प्रत्ययविधिः तदादि तदादि इत्युक्ते भू इत्येव तत् भू इत्येव तदादि भू इति अयमेव प्रकृतिभागः तदपि भवति अयमेव प्रकृतिभागः तदादिः अपि भवति भवतु तदनन्तरं किं जातं मध्ये विकरणप्रत्ययः शप् आगतः इदानीं किं कथम् इत्युक्ते भूशप् इति मिलित्वा अङ्गम् इति संज्ञा किं कारणम् इत्युक्ते अयं तिप्रत्ययः कस्मात् विहितः भू इत्यस्मात् विहितः तदादि इत्युक्ते भूधातुम् आधारीकृत्य भूधातुः आदिः कस्य समुदायस्य आदौ विद्यते भू इति आदौ विद्यते इति पृष्टे भूशप् इति मिलित्वा तदादि विद्यते इति कारणात् सम्पूर्णस्य अङ्गम् इति संज्ञम् एवं फलसिद्धये एव आचार्येण तत् सूत्रं पठितं यस्मात् प्रत्ययविधिः तदादि प्रत्ययेऽङ्गम् इति परन्तु इदानीं नागेशः किं वदति यद्यपि अङ्गसंज्ञाविधायकं तत् सूत्रं तथापि अस्माकं यदि कस्यचित् विशिष्टस्य अर्थस्य प्राप्तिः इष्टः तर्हि वयं किं कुर्मः सूत्रस्य विभागं कुर्मः सूत्रं विभज्य प्रथमस्य एकः अर्थः द्वितीयस्य एकः अर्थः इत्येवं यदि व्याख्यां कुर्मः तर्हि इष्टस्य अर्थस्य प्राप्तिः भवेत् इष्टस्य अर्थस्य प्राप्तये एवं सूत्रविभागं कर्तुं वयं शक्नुमः योगविभागात् इष्टसिद्धिः इति वैयाकरणसम्प्रदाये व्यवहारः अस्ति नागेशः किं करोति यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेऽङ्गम् इति एकं सूत्रं विद्यते किल तत् वयं किं कुर्मः अङ्गम् इति पृथक् कुर्मः यस्मात् प्रत्ययविधिस्तदादि प्रत्यये इति एवं यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेऽङ्गम् इति पृथक् एकं सूत्रं तेन सूत्रेण अङ्गसंज्ञा स्वीक्रियते सः अन्यः विषयः सः गतः परन्तु तस्मिन् सूत्रे यस्मात् प्रत्ययविधिस्तदादि प्रत्यये इति पर्यन्तमेव द्वितीयवाक्यत्वेन स्वीक्रियते तत्र यस्मात् प्रत्ययविधिः तदादि प्रत्यये इति एतावन्ति पदानि भवेयुः प्रत्यये इति विद्यते किल गृह्यमाणे इति एकं पदं शेषत्वेन वयं स्वीकुर्मः तर्हि प्रत्यये गृह्यमाणे इति अर्थः भवति तदनन्तरम् उपतिष्ठते इति अन्यत् एकं पदं स्वीकुर्मः तर्हि किं भवति प्रत्यये गृह्यमाणे यस्मात् प्रत्ययविधिः तदादि उपतिष्ठते इति भवति अयमर्थः यदि कुत्रापि सूत्रे प्रत्यये गृह्यमाणे प्रत्ययः गृहीतः स्यात् तर्हि तत्र सूत्रे सः प्रत्ययः यस्मात् प्रत्ययविधिः सः प्रत्ययः यस्मात् विहितः तदादि इति अंशः उपतिष्ठते तर्हि पश्यतु इति एवञ्च अनया परिभाषया प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणम् इति परिभाषया अंशद्वयस्य उपस्थितिः भवति तदादि इति अंशस्य
तदन्त इति अंशस्य इति उभयोः अंशयोः उपस्थितिः प्राप्तिः भवति। तदेव इतः पूर्वम् अस्माभिः दृष्टं। सन् इति विद्यते सनादिः सन्नन्तः धातुः, यः सनादिश्च विद्यते यश्च सन्नन्तः विद्यते तादृशस्य धातुः इति संज्ञा इति इतः पूर्वं दृष्टम्। अत्र किम् इत्युक्ते एतद्रीत्या पश्यतु, प्रत्यये गृह्यमाणे सनाद्यन्ता धातवः इति सन् इति प्रत्ययः गृह्यते, यस्मात् सः विहितः। अयं सन् प्रत्ययः कस्मात् विहितः? कृ इति धातोः विहितः। यस्मात् सः विहितः तदादि उपतिष्ठते, तदानीं तदादि इति अंशः उपतिष्ठते। तर्हि तस्मिन् सूत्रे सनाद्यन्ता धातवः इति सूत्रे सनादि इति एकः शब्दः आगच्छति, अर्थः न। सनादि किं कारणम्? अनेन सूत्रेण यस्मात् प्रत्यये विधिः तदादि प्रत्यये गृह्यमाणे उपतिष्ठते। एवञ्च तत्र सूत्रे सन् इत्युक्ते तत्र तदादि इत्यस्य सनादि इत्यर्थः। सनादि इति एकः अंशः उपस्थितः किल? कुत्र उपस्थितः अयम् अंशः? सनाद्यन्ता धातवः इत्यत्र। तत्र सन् इति विद्यते किल? आम्। एवञ्च सन् इति एतत् तदादि इति एतत् प्रति विशेषणं भवति। तदादि इति विशेष्यं, सन् इति विशेषणम्। अस्माकं शास्त्रे अन्यः नियमः अस्ति, येन विधिस्तदन्तस्य विशेषणं तदन्तस्य संज्ञा स्यात् इति। तर्हि सन् इत्यस्य सन्नन्तः इत्यर्थः। एवञ्च तदादिः सन्नन्तः। तर्हि यः तदादिः अर्थात् सनादिः, यः तदन्तः अर्थात् सन्नन्तः, तस्य एव धातुः इति संज्ञा। एवञ्च सनाद्यन्ता धातवः इत्यस्य सनादिः सन्नन्तः धातुः, अथवा सनादि प्रकृत्यादयः। सनादि इति 12 प्रत्ययाः। सनादीनाम् अत्र आदिशब्दः तावत् तत्र प्रभृतिवाचकः। सनादि इति सनादीनाम् आदिभूताः याः प्रकृतयः तदादयः। एवञ्च सनाद्यादयः सन्नन्ताः धातवः इति सिद्ध्यति। तत्र यदि सम्भ्रमः स्यात् तर्हि एकमेव स्वीकृत्य विचारं कुर्मः। तदेव मया उक्तं सन् इति। तर्हि सन् धातुः इति प्रथमं सूत्रे विद्यते। तर्हि सनादिः सन्नन्तः धातुः। यः शब्दः सनादिः विद्यते सन्नन्तश्च विद्यते सः धातुः। सनादिः सन्नन्तः कः? कृस इत्येव, न तु देवदत्ता सुकृस। एवञ्च एवं व्याख्यानेन किं भवति? अनया परिभाषया यः अंशः सिद्ध्यति, कः अंशः सिद्ध्यति? तदादिः इति अंशः सिद्ध्यति, तदन्तः इति अंशोपि सिद्ध्यति। एवं तदादि इति अंशस्य उपस्थितिः प्राप्तिः तावत् येन यस्मात् प्रत्यये विधिस्तदादि प्रत्यये उपतिष्ठते गृह्यमाणे इति एवं व्याख्यानेन तदादि इति अंशः उपस्थितः भवति। तस्य तदादि इति अंशस्य सूत्रे श्रूयमाणः सूत्रे निर्दिष्टः प्रत्ययः विशेषणं भवति इति कारणात् तत्र येन विधिस्तदन्तस्य इति सूत्रसञ्चारेण तदन्तांशः लभ्यते। एवं रीत्या अंशद्वयस्य प्राप्तिः भवति। एवञ्च सूत्रतः सिद्धः एव अर्थः परिभाषया उच्यते। एवञ्च एतादृशरीत्या इयं परिभाषा सिद्धा। तद्वदति यस्मात् प्रत्यये विधिः इति सूत्रे यस्मात् प्रत्यये विधिः तदादि प्रत्यये इति योगः विभज्यते गृह्यमाणे उपतिष्ठते इति शेषः। तेन तदाद्यन्त अंशः सिद्धः। तदाद्यन्त अंशः नाम परिभाषायां प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः इति पर्यन्तं यः अंशः सः अंशः अनेन प्रकारेण सिद्धः। तदाद्यन्तांशः सिद्धः। तदन्तांशस्तु तदन्तांशः कः? तदन्तस्य ग्रहणम् इति तदन्त इति अंशः विद्यते किल? सः अंशः येन विधिः इत्यनेन सिद्धः। स च शब्दरूपं विशेष्यम् आदाय विशेष्यान्तर असत्वे तत् अन्यः। यदि तावत् सूत्रे सन् इति विद्यते, सन् इत्यस्य सन्नन्तत्वं कथम् आनेतुं शक्यते इति पृष्टं। मया कथं विवरणं कृतम् इति पृष्टे तदादि इति एकः अंशः उपस्थितः भवति।
तदादिं प्रति सन् इति विशेषणम् इति कृत्वा सन्नन्तः इति एवं रीत्या सन्नन्तांशः मया आनीतः। अत्र ग्रन्थकारः वदति यदि तत्रैव सूत्रे किञ्चित् विशेष्यपदं स्यात् तर्हि तस्य विशेष्यस्य अयं प्रत्ययः विशेषणम् इति कृत्वा येन विधिः इति सूत्रेण प्रत्ययान्तं विशेषणान्तम् इति अर्थः कर्तव्यः। सः एकः प्रकारः, तत्र चिन्ता नास्ति। परन्तु यदि तत्र सूत्रे किमपि विशेष्यं नास्ति तर्हि शब्दस्वरूपम् इति एकं पदम् अस्माभिः स्वतः एव विशेष्यत्वेन अध्याहार्यं। शब्दस्वरूपं नाम शब्दः इत्यर्थः तावदेव। एवञ्च किमपि शब्दस्वरूपम् इति मनसि निधाय शब्दस्वरूपम् इत्येतत् विशेष्यत्वेन आदाय शब्दस्वरूपम् इत्येतत् प्रति सः सूत्रे विद्यमानः प्रत्ययः विशेषणम् इति कृत्वा तदन्तविधिः कर्तव्यः। उदाहरणं तत्र सनाद्यन्ता धातवः इत्यत्र सनाद्यन्ताः इति अस्ति, सनाद्यन्ताः के धातवः इति विशेष्यं न निर्दिष्टं। तर्हि वयम् एकम् आदाय विचारं कुर्मः, सन् धातुः इति विद्यते, तर्हि सन् शब्दस्वरूपं धातुः, शब्दस्वरूपं प्रति सन् विशेषणम्, अतः सन्नन्तं शब्दस्वरूपं धातुः। एवं रीत्या तत्र विवरणं कर्तव्यम्। स च शब्दस्वरूपं विशेष्यमादाय कदा विशेष्यान्तर असत्वे सूत्रे यदि स्वतः विशेष्यं स्यात् तर्हि तदेव आदाय वक्तव्यम्। एकः विषयः समाप्तः। अन्यः ननु यत्तु प्रत्ययेन स्वप्रकृत्यवयवकसमुदायाक्षेपात् तद्विशेषणत्वेन तदन्तविधिः इति तन्न। केचन वदन्ति शब्दस्वरूपम् इति विशेष्यम् अध्याहार्यम् इति नागेशः उक्तवान् किल, तत् मास्तु, अहम् अन्यम् उपायं वदामि इति केचन वदन्ति। कः उपायः इत्युक्ते पश्यतु, इदानीं यदि कश्चन प्रत्ययः सूत्रे निर्दिश्यते तर्हि सः प्रत्ययः स्वतः कुत्रापि न प्रवर्तेत, स्वतः न तिष्ठति कुत्रापि। इत्युक्ते सः प्रत्ययः यस्मात् कस्मादपि प्रकृतिभागादेव सः उपलभ्येत। किं कारणं? प्रत्ययः स्वतः न उपलभ्यते शास्त्रे लोके वा। कमपि प्रकृतिभागं कामपि प्रकृतित्वेन निर्दिश्य तस्मात् प्रकृतिभागात् अयं प्रत्ययः इति प्रकृतेः परत्र एव प्रत्ययः सर्वत्र विधीयते। तर्हि यदि प्रत्ययः निर्दिश्यते तर्हि स्वतः आक्षेपेण प्रकृतिभागस्यापि प्राप्तिः भवति, आक्षेपलभ्यः भवति प्रकृतिभागः। एवञ्च आक्षिप्तस्य प्रकृतिभागस्य अयं प्रत्ययः विशेषणं भवति इति कृत्वा विशेषणान्तम् इति स्वीकर्तुं शक्नुमः। अनेन प्रकारेण विशेषणान्तत्वम् आनेतुं शक्नुमः। एवञ्च शब्दस्वरूपम् इति तादृशविशेषणं न आवश्यकम् इति केचन वदन्ति। अत्रैव अहं वदामि। इदानीं सनाद्यन्ता धातवः भवतु, सन् धातुः इति विद्यते। सन् धातुः इत्युक्ते सन् प्रत्ययः कुत्रापि स्वतः स्वतन्त्रतया उपलभ्येत वा? नैव उपलभ्येत। यस्मात् कस्मात् प्रकृतिभागादेव सः विहितः स्यात्। एवञ्च सन् इत्युक्ते एव प्रकृतिं विना सन् न प्राप्नोति इति कारणात् सन् इत्यनेन आक्षेपात् प्रकृतिभागः प्राप्यते। एवञ्च तादृशप्राप्तस्य प्रकृतिभागस्य प्राप्तं प्रकृतिभागं प्रति अयं सन् सूत्रे विद्यमानः सन् विशेषणं भवति इति कारणात् सन् इत्युक्ते सन्नन्तम् इति एवं रीत्या सन्नन्तत्वम् आनेतुं तदन्तांशम् आनेतुं शक्नुमः इति केचन वदन्ति। तत् न। किं कारणम् इत्युक्ते तत्र प्रकृतिं विना यद्यपि विधानकाले प्रकृतेः परत्र एव प्रत्ययः विधीयते, तथापि यत्र यत्र प्रकृतिः यत्र यत्र प्रत्ययः तत्र सर्वत्र प्रकृतिः स्यात् इति नियमः नास्ति। बहुत्र प्रकृतिं विनापि इत्युक्ते यस्याः प्रकृतेः परत्र प्रत्ययः विहितः तां प्रकृतिं विना स्वयं प्रत्ययः उपतिष्ठते बहुत्र। एवञ्च तादृशसन्दर्भे अस्य व्यभिचारः भवति इति कारणात् तत्र प्रत्ययेन एव प्रकृतिभागस्य आक्षेपात् लाभः भवति इति तावत् न उचितम् इति तत् खण्डयति, तम् उपायं खण्डयति नागेशः। यत्तु प्रत्ययेन स्वप्रकृत्यवयवकसमुदाय आक्षेपात्
प्रकृते सन् इत्युक्ते सन् इति प्रत्ययेन सन् प्रकृतिः कः कृ स्वप्रकृत्यादिकसमुदायः कः इत्युक्ते कृ इत्येव अथवा कुत्र तत्र भवति इत्यत्र तिप् इत्युक्ते तिप् इति प्रत्ययः प्रकृतिं विना न तिष्ठति इति कारणात् भूषप् स्वप्रकृत्यादिकसमुदायः इत्युक्ते भूषप् तस्य आक्षेपात् प्राप्तिः भवति स्वप्रकृत्यवयवकसमुदाय आक्षेपात् तादृश प्रकृतिं प्रति विशेषणं भवति अयं प्रत्ययः विशेषणत्वेन तद्विशेषणत्वेन तदन्तविधिः इति यत् तत् न किं कारणम् इयान् इत्यादौ तादृशसमुदायेन व्यभिचारेण आक्षेप असम्भवात् इयान् इत्यादौ तादृशसमुदायेन व्यभिचारेण इत्युक्ते तादृशप्रकृत्यवयवकसमुदायः व्यभिचरितः अस्ति इत्युक्ते तं तादृशं प्रकृतिभागं त्यक्त्वा केवलं प्रत्ययः उपलभ्यते कुत्र इत्युक्ते यत् तत्र इदं परिमाणम् अस्य सः इयान् इति इयान् इति शब्दस्य विग्रहः कथं तत्र विवरणं शास्त्रीयप्रक्रिया कथम् इत्युक्ते इदम् इति प्रातिपदिकम् इदं परिमाणम् अस्य एवञ्च परिमाणार्थे कश्चन प्रत्ययः कः प्रत्ययः यत्तदेतेभ्यः परिमाणे वतुप् इति वतुप् प्रत्ययः यद्यपि तत्र सूत्रे यत् तत् एतद् इति त्रीणि एव निर्दिष्टानि तथापि समानान्तरसूत्रे इदं किमोरीष्की इति विद्यते तत्र इदम् इति शब्दात् परत्र विद्यमानस्य वतुप् प्रत्ययस्य किमिदम्भ्यां वोघः इति समानान्तरसूत्रं तत्र किम् इति प्रातिपदिकम् इदम् इति प्रातिपदिकम् एताभ्यां परत्र विद्यमानस्य वकारस्य घः आदेशः भवति किमिदम्भ्यां वोघः इति तेन सूत्रेण वतुप् अपि विधीयते वतुपि विद्यमान वकारस्य घ इति आदेशः अपि क्रियते तर्हि किं भवति इदं परिमाणम् अस्य इत्यर्थे इदम् इति प्रातिपदिकात् परत्र वतुप् प्रत्ययः वतुप् प्रत्यये वकारस्य स्थाने घ इति आदेशः तर्हि घतुप् इति भवति इदानीं घतुप् इत्यत्र घकारस्य केवलं घकारस्य आयनेयी नीयः पठगच्छ घां प्रत्ययादीनाम् इति य आदेशः तर्हि घतुप् इत्यत्र घकारस्य स्थाने इय अतुप् इयतुप् इति भवति यतुप् इत्यत्र पकारस्य हलन्त्यमित्संज्ञा लोपः इयतु इत्यत्र तकारोत्तरोगादुपदेशस्य लोपः इयत् इति भवति इदानीं किं भवति इदम् इयत् इति भवति अस्याम् अवस्थायाम् इदम् इत्यस्य एकः आदेशः इदं किमोरीष्की इति किं भवति अत्र इदम् इत्यस्य ईश् इति आदेशः ईश् षित् इति कारणात् षित्वात् सर्वादेशः भवति सम्पूर्णस्य इदम् इत्यस्य स्थाने ईश् इति भवति तर्हि ईश् इयत् इति भवति शकारस्य हलन्त्यं संज्ञा लोपः इयत् अत्र किं भवति तत्र पूर्वस्य तत्र यस्येति च इति सूत्रेण ईकारस्य लोपः भवति तर्हि इयत् इत्येव अवशिष्यते इदानीम् इयत् इति प्रातिपदिकम् अवशिष्टम् इदानीं किं जातं यस्मात् प्रकृतिभागात् इयत् विहितः सः प्रत्ययः एव उपलभ्यते प्रकृतिः न उपलभ्यते त्वया किम् उक्तं यत्र यत्र प्रत्ययः विद्यते तत्र सर्वत्र प्रत्ययेन प्रकृति आक्षेपः भवति आक्षेप उपायेन प्रत्ययस्य प्रकृतेः प्राप्तिः भवति इति उक्तं किल इयत् इत्यत्र व्यभिचारः प्रत्ययः एव विद्यते प्रकृतिः नास्ति एवञ्च एतादृशव्याप्तिः असमीचीना इति कारणात् अनेन उपायेन तदन्तांशस्य प्राप्तिः इति कथनं तावत् न उचितं यत्तु प्रत्ययेन स्वप्रकृत्यवयवकसमुदायाक्षेपात् तद्विशेषणत्वेन तदन्तविधिरिति तन्न इयान् इत्यादौ तस्य तादृशसमुदायेन व्यभिचारेण आक्षेप असम्भवात् यत्र प्रत्ययः इति अन्यः विषयः अनन्तरं पठामः श्रीगुरुभ्यो नमः।